योगि लोकातीतैर्योगिभिरन्तश्चिरवृद्या लोका बाला नित्याश्रेणीसमानद्युतिपुञ्जा गौरीमम्बाम्बुरुहाक्षि मम महमे प्रत्याहारध्यानसमाधि स्थितिभाजा नित्यं चित्ते न्यूति गुरुहामीदे चन्द्रापीडानन्दितमन्द स्मितभत्रा चन्द्रापीड म्बा मं बुरुहाक्षि मामि गौीमम्बा मम्बुरुहाक्षि मं मा आदिक्षान्तामक्षर विलसन्ति भूते भूते भूतकदम्बप्रसवित्री शब्दब्रह्मा ितविद्याविधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्वलितामी येयं सूक्ष्मात् सूक्ष्मतनुस्तां सुखरूपा गौरीमम्बा मम गुरुहाक्षि महमी गौरीमम्बा मम गुरुहाक्षि महमी त्यशुद्धो निष्कलये जगदीश साक्षी यस्या सर्गविधौ संहरणे च विश्वत्राणाक्रीडनो शिवपत्नी गुरुवाक्षि गुरुहा त्याकुक्षौरीनमकण्डजगदण्डं भूयोप्रादुरौदुत्थितमेव पत्या सार्धं तां न जतात्र विहरन्ती गौरीमम्बा मम गुरुहाक्षि मम मीडे गौरीमम्बा क्षी मीडे यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत् क्वापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीया गौरीमम्बा नानाकारै शक्तिकरं मयि भुवनानि व्याप्य स्वैरं क्रीडति हेयं स्वयमेका कल्याणीता कल्पलता मानति वाजा गौरीमं वामं गुरुहाशि मामि शक्लेशविनाश विदधाना णिदाना भक्त्या नित्यं जल्पति गौरी दशकं य वाचां सिद्धि सम्पदमग्र्यां शिवभक्ती तस्यावश्यं पर्वतपुत्रीं विदधाति तस्यावश्यं विदधाति तस्यावश्यं पर्वतपुत्रि विदधाति इति श्रीमत्परमांसपरिराजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमद् शङ्करभागवतः कृतौ गौरीदशकं सम्पूर्णम्